कादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं च वैने चन्नरः सदा परमं यो महत्तेजः परमं यो महत्तमः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्यजव्यता यतः सर्वाणि भूतानि भवत्यादिजुगागमे यस्मिच्च प्रलयं ध्यान्ति पुनरेव विवस्थये तस्य लोकप्रधानस्य जगन्नाथस्य भूपदे विष्णो नाम सहस्रं मे शृणुभावपजावहम् यानि नामानि पूर्णानि विख्यातानि महात्मनः ऋषिभिः तानि वक्ष्यामि भूतये ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दो नष्टस्तथा देवो भगवान् देवकीसुतः अमृतां सूर्मभो बीजं शक्तिर्देवजिनन्दनः त्रिसामाहृदयन्तस्य सान्ध्यर्थे विनियुष्यते विष्णुं जष्टुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदीप्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठिच्छन्तः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शूर्भवो भानुरतिबीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवच्चोपनो देव इति परमो मन्त्रः संगभन्नन्दगे शक्तिनिधिलहं सार्ङ्गदन्भागदाधरयित्यस्त्रं तथाङ्गवाणिरक्षोभ्यैति नेत्रं त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिक्पन्तः श्रीविश्वरूपैति ध्यानं श्रीमहाविष्णो प्रीत्यक्ते प्रणामधवे विनियोगः ध्यानं क्षीरोदन्तप्रदेशे शुचिमणिविलसच्चैकधे मौक्तिकानां मालाकृत्तासनस्तस्फटिकमणिनिभै मौक्तिकै मण्डितान्तः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयातरिनलिनगदा सङ्गभानिर्मुकुन्दः भूपादौ यस्य नाभिर्वियतसुरनिलचन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोध्यौ मुखमपि दगनो यस्य वास्तेयमस्तिः अन्तस्थं यस्य विप्सत्सुरनरकगगौभोऽपि गन्धर्वदैत्यै चित्रं रम्यते तन्त्रिभुवनमभुषं विष्णुभीषं नमामि ॐ नमो भगवते वासुदेवाय सान्धाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते रूपाय विष्णवे प्रभविष्णवे श्री ॐ विष्णवे प्रभविष्णवे मेघश्यामं बीजकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं ससङ्गचक्रं सकीरीटकुण्डलं सफीतवस्त्रं सरसीरुपेक्षणं सकालवक्षस्थलशोभिकौस्तभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनं मम्बुदश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्भागं श्रीवत्साङ्कितवक्षसं ऋग्विनी सत्यभामाभ्यां सहितं विष्टमाश्रये हरिः ॐ विश्वस्मै नमः विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्भावो भूतात्मा भूतपावनः भूतात्मा परमात्मा च भूतानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽधर एव च योगो योगविधानेता प्रधानपुरुषेश्वरः नारसिंहबभुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्तानुभूतादिनिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनोद्धाता विधाताधारुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनुत्तट्टत्तविट्टत्तवितोत्रवः
अघ्राह्य शाश्वतकृशो लौकिताक्षप्रदर्तनः प्रबोधस्त्रिकपुत्तामः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो धुरादर्श कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वधेता प्रजापवः अगः संवत्सरो व्याळ प्रत्यः सर्वस्य दर्शनः अजः सर्वेश्वर सिद्धः सिद्धि सर्वादिरच्युतः वृषागविगणेयात्मा सर्वजोगविनिसृतः वसुर्वसुमनः सत्या समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषागुदिः रुद्रो बगुधिरामभ्रुर्विश्वजोनिश्चतस्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातवः सर्वगः सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्को वेदाङ्गो वेदविक्कलिः लोकात्यक्षसुरात्यक्षो धर्मात्यक्षकृदाकृतः चतुर्विभक्चतुर्भन्द्रचतुर्भुजः राजुष्टुर्भोजनं भोक्ता शगिष्टुर्जगतादिजः अनघोऽपिचोजेता विश्वजोनिर्पुनर्वसुः उपेन्द्रब्राह्मणप्रांशु रवोघः शुचिरूचितः अदीन्द्रः सङ्ग्रहः सर्गो धृतात्मा निजमो जमः वेद्यो वेद्यसधा योगी वीरः माधवो मधुः अदीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य बहु श्रीमान् नमेहात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोपिदाम्बरिः मरीचिर्धमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृदिक् सर्वसिद्धिन्भा सत्यधा सत्यमासिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्वक्षी वाचस्पतिरुदारतिः अग्रणे ब्राह्मणे च नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो न भद्रात्मा संवृतः संप्रवर्तनः अगः संवत्सरो वह्निरनिलो धरणीधरः सुप्रसादप्रसादात्मा विश्वविद्भुवः सत्कर्ता सत्कृतः साधुर्जष्टुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्युचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाधीवृषभो विष्णुर्वृषभर्गो वृषोदरः वर्तनो वर्तमानश्च विविधस्तुतिसागरः सुकुजो दुर्धरो वात्ती महेन्द्रो वसुतो वधुः नैकरूपो बृहद्रूपच्छिविट्टप्रकाशनः ओजस्तेजस्थितिधरप्रकाशात्मा प्रतापनः वृत्तस्पट्टाक्षरो मन्द्रच्छन्द्रांशुर्भाष्करद्युतिः अमृतांशुत्वभो भानु सतबिन्दुसुरेश्वरः औषधं जगदस्तेतु तथ्यधर्मपराक्रमः भूतभव्यगमन्नादः पवनः पावनो नलः कामः कामकृत्कान्धः कामः कामप्रदप्रभुः युगाधिकृत्यगावर्तोऽनेकमायो महासनः अदृश्यो व्यक्तरूपज्जः सकस्रजितरञ्जिनद् इष्टो विशिष्टस्तिष्ठेष्टः शिखण्डीतकुशो वृजः क्रोधः क्रोधकर्ता विश्वबाहुर्महीधरः अच्युतप्रतिधः प्राणः प्राणरो वासवानुजः अपान्यतिर्दिष्टानामप्रमत्तप्रतिष्ठितः स्कन्दधरो दुर्यो भरतो वायुवागनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः असोघस्तारणस्तारः शूरसूरिजनेश्वरः अनुकूलः सदा वर्त्मः पत्नी पद्मनिपेक्षणः पद्मराभो रविन्दाक्षः भद्रगर्भः शरीरवृद् महर्तिरुद्धो भृत्तात्मा महोक्षो गरुडध्वजः अदुलः सरभो भीमः समजज्ञो हविर्हरिः सर्वलक्षणलक्षिण्यो लक्ष्मीवान् समितिज्ञः विक्षरो लोकितो मार्गो घेतुर्धामोदरः सः महीधरो महाभागो वेगभानपितासनः उद्भवक्षोपणो देव श्रीकर्पपरमेश्वरः करणं कारणं कर्ता विकर्ता गगनागुगः विवसायो विवस्तानः संस्थानः दानदोत्रुवः भरदुर्भरमस्पट्टः सुष्ठः पुट्टः सुरेक्षणः रामो विरामो विरजो मार्को नेजो नजो नजः
धीरशक्तिमदां श्रेष्ठो धर्मोद्धर्मविदुत्तमः वैकुण्ठं पुरुषप्राणः प्राणदः प्रणवमृदः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्दोक्षयः ऋतुष्युदर्शनकालः परमेष्टिपरिकृतः उग्रः संवत्सरो दक्षो विश्वामो विश्वदक्षिणः विस्तारस्तावरस्तानः प्रमाणं बीजमव्ययम् अर्थो महाघोषो महाभोगो महाधनः अनिर्विन्नस्तभिष्टो भूर्धर्मयूपो महामकः नक्षत्रे विनिर्नक्षत्रे क्षमक्षामसमीहनः यज्ञहितो महेज्ञकृतिः सस्यं सदाङ्गतिः सर्वदर्शी विभुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुप्रदः सुमुखक्षूक्ष्मः सुगतः सुकृत् मनोहरो जिदक्रोलो वीरबाहुर्विधारणः स्वापनस्वसो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सी रत्नगर्भोदनेश्वरः धर्मगद्धर्मी सतसस्तमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गपस्तिनेमिकः सत्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववद्गुरुः उत्तरो गोपतिर्गोप्धा ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमो वोवृतवः सोमः पुरुषित्पुरुषोत्तमः विनयोजयः सत्यसन्तो दासार्घातास्वदात्मतिः जीवो विनयिदाताक्षी मुकुन्दो मुदविक्रमः अम्भो नितिर्नन्दात्मा महोदधिसयोऽन्तकः अजो महार्गः स्वापाप्यो चिता मित्रप्रमोदनः आनन्दोऽनन्दनः सद्यं आनन्दोऽनन्दनोऽनन्दः सत्यधर्मत्रिविक्रमः महर्षि कविधाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रितथाक्षो महासिंहकृतान्तकृत् महावरागो गोविन्दः शुशेन जनः दधिः दुर्यो गभीरो गगनो गुप्तच्छक्रगदाकृजः एतास्वाङ्गच्चिदकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वृक्षो वृक्षराक्षो महामनः भगवान् मघानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यः शकिष्ठगतिसत्तमः सुनन्वाकण्डभरसुद्धारुणोद्रविणमृतः त्रिविष्टस्वभृत्याशो वाचस्पतिरजो निजः त्रिसामासामकः सामानिर्वाणं भेषजं विषग सन्न्यासकृत्तमच्चान्धो निष्ठा चान्दिवरायणम् सुभाङ्गसान्दिदत्कट्टा कुमुदक्कमले जयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्तो नभृत्तात्मा क्षंक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीमति श्रीमताम्बरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रेयः श्रीमान् लोकत्रयाशयः गच्छस्सङ्गस्सदानन्दो नन्दर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिशिन्नसंशयः उदीर्ण सर्वसंक्षुक्षुरणीशस्वास्वदस्थितः भूषयो भूषणो भूतिर्विशोकस्वगणाजनः अच्छिष्मानच्छिदकुम्भो विशुधात्मा विशोदनः अनिरुद्धप्रतिरथः प्रत्युम्नोमुखविक्रमः कालनेमिनिघावीरः सौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशभक्तेशिकागरिः कामदेवः कामबालः कामी गान्धकृदागमः अनिर्देशमुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मविवर्तनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महादेजा महारगः महाकृतुर्महायज्ञो महाकविः स्तव्यस्तव्यप्रियस्तोक्तं श्रुतिस्तोधारणप्रियः पूर्णपूरयिधा पुण्यकीर्णकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुधेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुवनाकविः सत्कधिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यजुश्रेष्ठः सन्निवासः सुरामणः भूतावासो वासुदेवः सर्वासो निलयो नरः दर्पः दर्पदो दृग्धो दुद्धरो तादराचितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्दमूर्तिमान् अनेकमूर्तिरव्यक्ता सदमूर्ति सदाननः एकोनेकस्तमकः किञ्जन्मदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्छन्दनागतिः वीरः विषमः शून्यो कृदासीरज्जलज्जलः अमानीमानधो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेधेयो धन्यः सद्यमेतातरातरः तेजो वृषो धितिधरः सर्वसत्तां प्रदाम्बरः विग्रहो निग्रहो विग्रो नैकः सिंहगदाकृजः
चतुर्मूर्तिर्चतुर्बाहुश्चतुर्दीपश्चतुर्गदे चतुरात्मा चतुर्वाहश्चतुर्भेदविवेकवान् क्षमाभर्त्वान् भर्तात्मा दुर्जशोदुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासा दुरानिगा सुभाङ्गो लोहसारङ्ग सुगन्धु सन्द्रवर्तनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवक्षुन्दरो सुन्धो रत्नरावलोचनः अर्को भाजनसरस्कण्ठे जयन्तः सर्वविघ्नैः सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाकृतो महागर्दो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः प्रचन्यो भावनोनिलः अमृतासो मृतबभुः सर्वज्ञो सर्वतोमुखः सुलभः सुप्रदक्षत्रचत्रुचत्रदामनः यक्रोधोत्तुम्बरोत्तज्ज चाणूराद्रनिषूदनः सहस्राब्धिर्सप्तदिग्वः सप्तैधा सप्तवागनः अमूर्तिरणभोजित्यो भयकृद्भयनाशनः अणुर्बृहद्बृहस्थूलो गुणभृण्यर्गुणोभान् दस्वास्याग्राक्कं स्वावत्सवर्तनः भारभृत्तदितो जोगी जोगीशः सर्वकामदः आश्रमश्रमणक्षामः सुवर्णो वाजुवागनः धनुर्धरो धनुर्धेतो दण्डो धपतिदातमः अपराजित सर्वसगो निजन्तो निजमोजमः सत्त्वहान् सात्त्वकः सत्य सत्यधर्मपरायणः अभिप्रायप्रियाहुर्गप्रियगप्रीतिवर्तनः विगाय सकधर्ज्योतिर्सुरोचर्भिर्विद्गुभुः रविर्विरोचनः सूर्यो सविता रविलोचनः अनन्तो कृतबुद्भोक्ता सुखतो नैकजोकृतः अनिर्विन्नः सदावर्षी लोकाधिष्ठानमद्भुतः सनात्सनादनदवः कविलः कविरद्विजः स्वस्तिदः स्वस्ति भुक्स्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरौद्रो कुण्डले चक्के विद्वमूर्तिदसादनः सप्ताधिकः सप्तसखः स्थितिरः सर्वैकरः अक्रूरमेषलो दक्षक्षिणश्चमिनाम्बरः इत्युत्तमो वीधवयः पुण्यश्रवणकीर्तनः युक्तारणो दुष्कृतिका पुण्यो दुःस्वप्ननाशनः वीरः रक्षणच्छन्दो जीवनं पर्यवस्थितः अनन्तरूपोऽनन्दश्रीजितमन्युर्भजापकः चतुरस्रोगभीरात्मा विदिशो व्याधितोषितः अनादिर्भूर्भुभो लक्ष्मी सुबीरो रुजिराङ्कदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोद्धाता पुष्पकासप्रजाकरः ऊर्ध्वगः सत्पदाचारः प्राणधः प्रणववनः प्रमाणं प्राणनिलय आधारनिलयोदात पुष्कराज प्रजाकरः ऊर्ध्वगः सत्पदच्चारः प्राणधः प्रणववनः प्रवाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविधेकात्मा जन्ममृत्युजरादीर्घः पूर्ववस्वस्थविस्तारः सविता प्रपितामकः यज्ञो यज्ञपतिज्ञा यज्ञाङ्गो यज्ञवागणः यज्ञपृद्यज्ञघ्नज्ञी यज्ञभुक्यज्ञसाधनः यज्ञाञ्जगृष्टयज्ञुक्या मन्नमन्नाद एव च आत्मयोनिस्वसंजातद्वैकानः सामगायनः देवगीनन्दनश्रेष्ठः शिरीशः पावनाथनः सर्गपेण्णन्दघीशक्ति सार्गदन्दागदाधरः रताङ्गवाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमालीकधीशाङ्ग्रे सङ्ग्रे चित्रे जनन्तहि श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालीकधीशाङ्ग्रे सङ्ग्रे चक्रे जनन्तहि श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालीकधीशाङ्ग्रे सङ्ग्रे चक्रे जनन्तहि श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इति संकीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं ययिदं शृणुयात् नित्यं चक्षाभिं परिकीर्तये नासुभप्राप्नुयात्किञ्चित् स्वपुत्रेकजमानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृत्सद्या शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मामर्थार्थी चाप्नुयात् प्रजान् कामानवाप्नुयात् कामे प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्यस्य दोत्ताय शुचिस्तत्कदमानवः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यदा प्राप्नोति विपुलं जाति प्राधान्यमेव च अचलां श्रेयमाप्नोति श्रेयं प्राप्नोत्यनुत्तमं न भयं वचिदाप्नोति वीर्यं तेजश्च विद्यते सद्य रोगाद्यदुर्गुणिमाङ्गलरूपगुणान्वितः रोगाच्च मुच्यते रोगात् बद्धो मुच्येत जन्तनात् अयान् मुच्येत बीजस्तु मुच्येदापन्नापदः दुर्गान्यादिशदस्याशु पुरुषः पुरुषोत्तमं सुमन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वभावविशुद्धात्मा जातिब्रह्मसनातनं न वासुदेव भक्तानामशुभं विद्यते वचित् जन्ममृत्युजराप्यादि भयं नाभ्युपजायते इवं स्तववधीयान सिद्धा भक्तिसमन्वितः
युज्येताग्रसु कक्षाति श्रीधृतिस्मृतिकीर्तिभिः यक्तोदो न च माधुर्यन्न लोभो नासुभामतिः भवद्धिकृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौषगन्धार्कनक्षत्राकं त्वदिशो भूमहोदधिः वासुदेवस्य वीर्येण विदृधानि महात्मनः ससुरासुरगन्धर्वक्षयक्षरगराक्षिषं जगद्वेषमर्थदेशकृष्टस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्तद्देशो बलकृति वासुदेवाच्यहान्यासु क्षेत्रक्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रमुखो धर्मो धर्मस्य प्रवृज्यतः ऋषयपितरो देवा महाभूतानि दातवः जग्गमाजग्गमञ्चेतज्जगन्नारायणोत्तमं योगो ज्ञातं तदास्याख्यं विद्याशिल्पादिकर्म च वेदास्त्रात्राणि विज्ञातज्ञेतः सर्वं जनार्दनात् एको विष्णुं महद्भूतं प्रथभूत्यान्यकेशकरः श्रीं लोका सर्वभूतात्मा आभुक्ते विश्वभुगव्यज इमं स्तवं भगवतो विष्णो नाम सहस्रकं पट्टधे पण्डिते नित्यं श्रेयं प्राप्तं सुखानि च विश्वेश्वरभजं देवं जगदं प्रभुपव्ययं भयन्तीय पुष्कराक्षं नदे यान्ति पराभवं नदे यान्ति पराभवं ॐ नमः हि अर्जुन उवाच पद्मपत्रविशालाक्ष भक्तनामसुरोत्तमः बद्धानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवः शोकमेकेन श्लोकेन स्तुतहेमेन संशयः स्तुत एवेन संशय ॐ नमः हि व्यासोवाच वासनात् वासुदेवस्य वासिदं भुवनत्रयं सर्वभूतनिवासोऽपि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुत ॐ नमः हि पार्वत्युवाच केनो भायेन नकुला विष्णो नाम सहस्रकं पट्टधे पण्डितैर्नित्यं स्वादिमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम परायणे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम परायणे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम परायणे श्रीराम नाम परायण ॐ नमः हि ब्रह्मोवाच नमोऽस्त्वन्धाय सहस्रमूर्तये सहस्रपादाक्षिशिरोधभागवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिजुगधारिणे नमः सहस्रकोटिजुगधारिणे नमः ॐ नमः हि संजय उवाच यत्र योगेश्वर कृष्णो अत्र वार्तो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याचिन्तयन्तो मां येन पर्यभाषते तेषां नित्याभियुक्तानां योगक्षेमं वराम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता शिथिलाटपीठा घोरेषु व्याधिषु वर्तमानः संकीर्त्या नारायणः शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रभुतेषु भावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि नारायणायेति समर्पयामि हरिः ओम् ओम चर्वर्धमग्निमुद्रद्य सुल्यां संगृह्य मध्यमां संप्रज्वाल्य शिवाग्नेराभ्यागनायाग्नेः पुष्टगे च अकाराध्यैकीश्वरैकी षोडशाङ्गुलानित्वान् बलासान् जुह्यात् ओमकाराय स्वाहा ओमकाराय स्वाहा ओमिकाराय स्वाहा ओमिकाराय स्वाहा ओमकाराय स्वाहा ओमकाराय स्वाहा ओमकाराय स्वाहा ओमकाराय स्वाहा ओमकाराय स्वाहा ओमकाराय स्वाहा